ओम मनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पाठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे वयं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रम् आदाय विचारविमर्शं कृतवन्तः। तत्र अस्माभिः सर्वादौ तावत् उच्चैः नीचैः इत्यादीनि उदाहरणानि प्रदत्तानि क्रमशः पञ्च। उच्चैः नीचैः कृष्णः श्रीः ज्ञानम् इति पञ्च इमानि उदाहरणानि प्रदत्तानि वर्तन्ते। तानि सूत्रे प्रातिपदिकार्थे प्रथमा भवति इत्यंशस्य उदाहरणभूतानि भवन्ति। अतः इमानि पञ्च उदाहरणानि तत्र अस्माभिः साधितानि। ततश्च तत्र स्पष्टमेव तत्र ग्रन्थे उक्तम् अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं। किमर्थम् एते एव भवन्ति इति स युक्ति अस्माभिः ग्रन्थे तत्र पठितं। ततश्च तत्र अनियतलिङ्गास्तु लिङ्गमात्राधिक्यस्य नाम येषां नियतं किमपि लिङ्गं न भवति तानि तु प्रकृते लिङ्गमात्राधिक्यस्य उदाहरणत्वेन ग्राह्याणि। अतः तटः तटीतटम् इत्यादीनि रूपाणि तत्र लब्धानि भवन्ति इति तत्र अस्माभिः पठितं। ततश्च परिमाणमात्रे अस्माभिः उदाहरणं पठ्यमानम् अस्ति। तत्र मूले उक्तं परिमाणमात्रे द्रोणो व्रीहिः इति। तत्र द्रोणरूपं यत्परिमाणं तत्परिच्छिन्नो व्रीहिः इति अर्थः भवति इति तत्र मूले अस्माभिः पठितं। तत्र परिमाणार्थः अतिरिक्तः प्रातिपदिकार्थात् अत्र भवति। अतः तस्मिन् परिमाणार्थे सति अपि प्रथमा विभक्तिः अत्र स्थिता भवतु एतदर्थं तत्र परिमाणग्रहणं कृतं वर्तते। परिमाणार्थस्य बोधे जाते सत्यपि प्रथमा विभक्तिः तत्र भवतु इति कश्चन विषयः अस्माभिः पठ्यमानः अस्ति। तत्र गतपाठस्य अन्ते अस्माभिः व्याख्यायाः पङ्क्तयः इत्थं लक्षिताः। तत्रोक्तं द्रोणरूपमिति तथा च अभेदान्वयस्य बाधादेव द्रोणपरिमाणस्य व्रीहिव्यक्तेश्च परिच्छेद्यपरिच्छेदकभावेन अन्वयाभ्युपगमात् न उक्तदोष इति भावः। ननु द्रोणशब्दस्य परिमाणविशेषवाचिनः नियतपुल्लिङ्गत्वे प्रातिपदिकार्थमात्रे इत्येव सिद्धम्। यदि तु अस्त्रियामाढकद्रोणौ इति द्विलिङ्गता तर्हि लिङ्गमात्राधिक्ये इत्येव सिद्धम्। तत् किं परिमाणग्रहणेन इति चेत् तत्राह इति अग्रे किञ्चन विवरणम् अत्र क्रियमाणं वर्तते। नाम परिमाणग्रहणं कुतः कर्तव्यमिति तत्र युक्त्या शास्त्रीयया भाषया अस्मान् बोधयन्नस्ति अधुना ग्रन्थकारः व्याख्याता च। एतावान् विषयः गते पाठे श्रुतः। अयं द्वितीयः पाठः अस्माकं क्रमे आसीत्। अधुना तावत् प्रकरणस्यास्य कारकप्रकरणस्यास्य तृतीयः पाठः अस्माकं क्रमे आरब्धो भवति। एवं किल अधुना तावत् अस्माकं क्रमे प्रकरणस्यास्य तृतीयः पाठः आरब्धः भवति इत्युक्तमेव। आम्, तत्र अग्रे कथयति व्याख्याता पश्यन्तु प्रत्ययार्थे परिमाण इति
मूले उक्तं खलु प्रत्ययार्थे परिमाणे प्रकृत्यर्थः अभेदेन संसर्गेण विशेषणम्। प्रत्ययार्थस्तु परिच्छेदकभावेन व्रीहौ विशेषणमिति विवेकः। नाम अयम् अर्थः वस्तुतः अत्र भवति। अस्याः पङ्क्तेः सरलतया अर्थं कथयामः चेत् तदेव, नाम प्रकृते द्रोणः परिच्छेदकः वर्तते, व्रीहिः परिच्छेद्यः वर्तते। परिच्छेद्यपरिच्छेदकभावः कश्चन अत्र उदाहरणे वर्तते। परिमाणाधिक्यार्थः अत्र शब्दस्य वर्तते, अतः तत्रापि प्रथमा विभक्तिः अपेक्षिता। तदेव प्रत्ययार्थः नाम द्रोणः इत्यत्र प्रत्ययः यः सुप्रत्ययः, तस्य यः अर्थः सः परिमाणं। प्रकृत्यर्थे द्रोणरूपिणी या प्रकृतिः वर्तते, प्रकृत्यर्थः यः वर्तते सः प्रत्ययार्थे खलु। प्रत्ययार्थः यः परिमाणरूपः तस्मिन् प्रत्ययार्थे प्रकृत्यर्थः अभेदेन संसर्गेण विशेषणं भवति इति। प्रत्ययस्य यः अर्थः सः तु व्रीहौ विशेषणं भवति इति। तद् व्याख्यातुः भाषया अपि एकवारं पश्यामः। कथयति न हि द्रोणत्वेन रूपेण परिमाणविशेषवाचि द्रोणशब्दात् स्वार्थे प्रथमा विभक्तिरिष्यते, एवं खलु। नाम द्रोणत्वेन रूपेण, नाम द्रोणत्वरूपं पुरस्कृत्य परिमाणविशेषवाचि द्रोणशब्दात् स्वार्थे प्रथमा विभक्तिरिष्यते इति नास्ति। कथयति येन प्रातिपदिकार्थमात्रे इत्यनेन गतार्थता स्यात्, एवं खलु। नाम केवलं द्रोणत्वरूपं पुरस्कृत्य एव अत्र प्रथमा विभक्तिः नैव इष्यते। तथा चेत् द्रोणगतं यद्द्रोणत्वं वर्तते तस्य तु प्रातिपदिकार्थे एव अन्तर्भावः भवति खलु। स्वस्य अर्थः स्वार्थः, अर्थात् जातित्वं, तत्तु प्रातिपदिकार्थे एव अन्तर्भवति। प्रातिपदिकार्थे एव अन्तर्भवति यदि, तर्हि तु प्रातिपदिकार्थमात्रे प्रथमा इत्यनेन एव गतार्थता भवति, एवं खलु। कथयति किन्तु द्रोणत्वेन परिमाणवाचिनः द्रोणशब्दात् परिमाणत्वसामान्यरूपेण द्रोणपरिमाणे विवक्षिते प्रथमा विभक्तिर्विधीयते इति भेदः अस्ति। सूक्ष्मः भेदः अस्ति, परन्तु अयमेव भेदः अत्र अजागरूकतया बुद्धौ स्थापनीयः। नाम द्रोणपरिमाणे विवक्षिते प्रथमा विभक्तिः अत्र भवतु इति विवक्षितम् अस्ति। द्रोणत्वे प्रथमा विभक्तिः भवतु इति न। द्रोणत्वे सति तत्र तन्नाम परिमाणार्थे, तत्र परिमाणार्थः यः तत्र वर्तते द्रोणपरिमाणे विवक्षिते तत्र प्रथमा विभक्तिः अपेक्षिता अस्ति। कथयति अग्रे ततश्च प्रत्ययार्थे, नाम प्रत्ययार्थे परिमाणे प्रकृत्यर्थः इत्यादि पङ्क्तिः अस्ति खलु मूले, तां पङ्क्तिम् अधुना व्याख्याति। ततश्च प्रत्ययार्थे परिमाणसामान्ये, एवं खलु। नाम प्रत्ययस्य अर्थः परिमाणसामान्यम् इति, एवं खलु। द्रोणशब्दार्थात्मकप्रकृत्यर्थः परिमाणविशेषः। द्रोणशब्दार्थात्मकप्रकृते, नाम द्रोणरूपिणी या प्रकृतिः वर्तते तस्याः परिमाणविशेषः यः अर्थः वर्तते, परिमाणसामान्यार्थः एकः, परिमाणविशेषार्थः एकः इति भेदः अस्ति अत्र। परिमाणसामान्यार्थः प्रत्ययार्थः, परिमाणविशेषार्थः प्रकृत्यर्थः। प्रत्ययः कः? सुप्रत्ययः। प्रकृतिः का? द्रोण इति। सम्यक्। कथयति सामान्यविशेषात्मक अभेदसंसर्गेण अन्वेति, एवं खलु। नाम प्रत्ययार्थे प्रकृत्यर्थः अन्वेति इत्यस्य व्याख्यानम् एषा पङ्क्तिः, एवं खलु। कथयति परिमाणसामान्यात्मकप्रत्ययार्थस्तु
परिच्छेद्य परिच्छेदकभावेन व्रीहौ अन्वेति। तस्य अन्वयः व्रीहौ नाम तर्हि मूले यदुक्तं खलु विशेषणम् अर्थात् अन्वयः सम्बन्धः इति भावः एवं खलु कथयति। तथा च द्रोणाख्यपरिमाणविशेषात्मकं यत्सामान्यपरिमाणं द्रोणाख्यपरिमाणविशेषात्मकं यत्सामान्यपरिमाणं तत्परिच्छिन्नो व्रीहिः इति बोधः फलति। एषः बोधः अत्र जायते उदाहरणेन कथयति। अन्यथा द्रोणाख्यपरिमाणविशेषपरिच्छिन्नः व्रीहिः इति बोधः स्यात्। बोधः कः अत्र जायेत परिमाणसामान्यस्य बोधः अत्र प्रतीयेत। तदेव उक्तं परिमाणसामान्यं न प्रतीयेत इति। परिमाणसामान्यस्य एव प्रतीतिः अत्र भवतु तदर्थमेव परिमाणग्रहणम् इत्यर्थः। अर्थात् परिमाणार्थे गम्यमाने अपि प्रथमा विभक्तिः भवतु इति विशेषः अत्र शास्त्रीयया भाषया उक्तः वर्तते। तदेव परिमाणसामान्यार्थः परिमाणविशेषार्थः कस्य वर्तते, कस्य च अन्वयः क्व वर्तते इति सर्वस्यापि अत्र विवरणं कृतं वर्तते। एवं खलु अर्थः कः अवबुद्धः भवति आहत्य तत् प्राक्तनपङ्क्तौ उक्तम् अस्ति। पश्यन्तु प्राक्तनपङ्क्तिः का द्रोणरूपं यत्परिमाणं तत्परिच्छिन्नो व्रीहिः इत्यर्थः। अस्यां पङ्क्तौ आहत्य अर्थः यः लभ्यते सः अयम् अर्थः। कथं लभ्यते इति प्रत्ययार्थे परिमाणे प्रकृत्यर्थः भेदेन संसर्गेण अन्विशेषणं तच्च व्रीहौ विशेषणं प्रत्ययार्थः यः वर्तते सः च व्रीहौ विशेषणम् इत्यनेन विवरणेन तत्र कः अर्थः आहत्य अत्र लब्धो भवति तत् स्पष्टीकृतं वर्तते। एवं खलु तर्हि अयमत्र कश्चन विशेषः उक्तः नाम तदेव तत्र परिमाणमात्राधिक्ये प्रथमा विभक्तिः भवतु इति एतस्य उदाहरणम् इदम् उक्तं वर्तते। तदर्थमेव च परिमाणग्रहणमपि सूत्रे कृतं वर्तते इति सामान्यतया एतं ग्रन्थमादाय अत्र अस्माभिः विश्लेषणं कृतं, व्याख्या अपि पठिता। उद्ग्रन्थेषु तु अत्र इतोपि महान्तः पूर्वपक्षाः तेषां समाधानानि एवं रीत्या महान्तः विचारः अत्र प्रातिपदिकार्थसूत्रे कृताः भवन्ति। विशिष्य न्यायग्रन्थेषु अपि अस्य प्रातिपदिकार्थविषये चर्चा लभ्यते। यथा व्युत्पत्तिवादः इति वर्तते, तत्र पाणिनेः कारकप्रकरणमादाय महान्तः विचारः सिद्धान्तपरतया कथिताः वर्तन्ते। परन्तु सद्यः एतद् ग्रन्थं पुरस्कृत्य प्रौढानामपि येषां विषयाणां मूलतः सामान्यः सरलः अर्थः ज्ञातः भवतु व्याख्याम् एतां पुरस्कृत्य इत्येव लक्ष्यं वर्तते। अस्तु, इदानीम् अन्ते तत्र वचनग्रहणमपि कृतं वर्तते। एवं खलु यतोहि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति उच्यते। तर्हि वचनम् इति वचनमात्रे प्रथमा इत्युक्तं खलु। अपि च सूत्रार्थकरणसमये तत्र किमुक्तं संख्यामात्रे च प्रथमा स्यात् इति पूर्वमुक्तवान् आसीत् व्याख्याता वचनं संख्या इति वक्ष्यते, तदधुना उच्यमानं वर्तते। तत्र कथयति एषः व्याख्याता इंगितं करोति वचनं संख्येति। अग्रे कथयति पूर्वाचार्यैः तथा संज्ञाकरणादिति भावः। नाम प्राक्तनैः आचार्यैः संख्यायाः वचनम् इति संज्ञा कृता वर्तते इति कथयति। तथा च संख्यामात्रे प्रथमा लभ्यते इति अर्थः अत्र ग्राह्यः। कथयति न च लिङ्गमात्राधिक्ये परिमाणमात्राधिक्ये इतिवत् संख्यामात्राधिक्ये इति कुतो न व्याख्यातम् इति वाच्यम्
एवं खलु। सर्वत्र आधिक्ये आधिक्ये इत्युक्तं खलु, लिङ्गमात्राधिक्ये परिमाणमात्राधिक्ये, तद्वत् सङ्ख्यामात्राधिक्ये इति सूत्रार्थकरणसमये कुतो नोक्तम्? एवं खलु, सूत्रार्थकरणसमये किमुक्तं? सङ्ख्यामात्रे च प्रथमा स्यात् इत्युक्तं, सङ्ख्यामात्राधिक्ये प्रथमा स्यात् इति नोक्तम्। एवं खलु। कथयति केवललिङ्गपरिमाणयोः क्वापि उपस्थित्यभावेन तथा व्याख्याने अपि एक-द्वि-बहुशब्देषु एकत्वद्वित्वबहुत्वानां केवलानां नियतोपस्थितिसत्त्वेन सङ्ख्यामात्रे इत्येव व्याख्यातुम् उचितत्वात् इति। नाम तत्र केवललिङ्गपरिमाणयोः क्वापि उपस्थित्यभावेन, नाम लिङ्गं यद्वर्तते, परिमाणं यद्वर्तते, तत्तु क्वापि उपस्थितं न भवति, प्रातिपदिकार्थं विना उपस्थितं न भवति। एवं खलु। कथयति तथा व्याख्याने अपि, नाम एवं रीत्या अत्र व्याख्यानं क्रियते चेदपि एक-द्वि-बहुशब्देषु एकत्वद्वित्वबहुत्वानां केवलानां नियतोपस्थितिसत्त्वेन, नाम तत्र एक-द्वि-बहु एते सङ्ख्याशब्दाः वर्तन्ते खलु, एतेषां केवलानां नाम एतेषां नियततया उपस्थितिः भवति, उपस्थितेः विद्यमानत्वं भवति, अथवा उपस्थितिसत्त्वेन अथवा उपस्थितिर्जायते कस्य एतेषाम् अर्थविशेषस्य। तर्हि सङ्ख्यामात्रे इत्येव व्याख्यातुम् उचितत्वात्। अतः सङ्ख्यामात्रे इत्येव तत्र कथनीयं, नाम अत्र आशयः एषः वर्तते, सङ्ख्यार्थस्य नियमेन क्वचित् उपस्थितिः भवति, एवं खलु। परन्तु नाम प्रातिपदिकार्थं विनापि उपस्थितिः भवितुम् अर्हति, परन्तु लिङ्गस्य परिमाणस्य च प्रातिपदिकार्थं विना उपस्थितिः न भवति, नाम केवलं लिङ्गपरिमाणयोः क्वापि उपस्थितेः अभावः एव भवति, उपस्थितिर्न जायते, एवं खलु। अतः प्रातिपदिकार्थे सत्यपि तत्र लिङ्गग्रहणस्य प्रयोजनं तु उक्तमेव, लिङ्गमात्राधिक्ये इति, अतः तत्र लिङ्गग्रहणं कर्तव्यमेव। प्रातिपदिकार्थे सति परिमाणार्थाधिक्ये सत्यपि प्रथमा विभक्तिः भवतु, अतः परिमाणग्रहणं कृतम्, एवं खलु। परन्तु सङ्ख्यामात्रत्वं, नाम सङ्ख्यार्थः यः वर्तते, एकत्वं द्वित्वं बहुत्वं यद् वर्तते, तत्तु स्वयमपि नियततया उपस्थितं भवति, नाम तस्य बोधः स्वयमेव जायते, प्रातिपदिकार्थविशेषः तत्र अपेक्षितः इति नास्ति। अतः सङ्ख्यामात्रे प्रथमा भवति इति व्याख्यातव्यं, नाम एवम् एव व्याख्यानं तत्र मूले कर्तव्यम् अथवा कर्तुम् उचितम् इति कथयति। इति स्वपक्षात् न कथयति, अग्रेपि कथयन्नस्ति। किम् अत एव भाष्ये वचनग्रहणांशे एको द्वौ बहवः इत्युदाहृतम्, एवं खलु। वचनग्रहणांशे तत्र एकः द्वौ बहवः इति एवं रीत्या उदाहरणं प्रदत्तं वर्तते। कथयति अग्रे, ननु एकः द्वौ बहवः इत्यत्र इतोपि अस्माभिः एतन्न ज्ञातं वर्तते, नाम सङ्ख्यामात्रे प्रथमा भवति इति कुतः उच्यते, तस्मिन् विषये तु अधुना चर्चा कर्तव्या वर्तते। कथयति एकः द्वौ बहवः, मूले उदाहरणानि प्रदत्तानि खलु, एकः द्वौ बहवः कथयति इत्यत्र एकत्वद्वित्वबहुत्वानां नियमेन उपस्थित्य प्रातिपदिकार्थे इत्येव सिद्धे वचनग्रहणम्, इत्येव सिद्धे वचनग्रहणं व्यर्थम् इत्यतः, नाम एक इति शब्दे उच्चार्यते सति, द्वि इति शब्दे उच्चार्यते सति, बहु इति शब्दे उच्चार्यते सति एकत्वद्वित्वबहुत्वानां नियमेन उपस्थितिः भवत्येव खलु। नाम नियमेन कस्यचन अर्थस्य उपस्थितिः जायते एव खलु, अतः प्रातिपदिकार्थे प्रथमा विभक्तिः भवति, एतेनैव तत्र प्रथमायाः निर्वाहो भवति खलु इति उच्यते। पूर्वं तु यदुक्तं तत्र तु उक्तं, नाम सङ्ख्यामात्राधिक्यमिति कुतः न उच्यते, तत्र विवक्षा आसीत्, नाम एतेषां
एकत्वद्वित्वबहुत्वादीनां नियततया उपस्थितिः जायते खलु। अतः संख्यामात्रे प्रथमा भवतु इति पूर्वम् उक्तं। प्रातिपदिकार्थं विनापि उपस्थितिः भवति इत्युक्तं। प्रातिपदिकार्थः तत्र नास्ति इति तु नोक्तम् इत्यपि कश्चन अत्र सूक्ष्मः भेदः प्राक्तनपङ्क्तौ विचारितः, अधुना च विचार्यमाणः यः विषयः अस्ति तयोः वर्तते। सम्यक्। अग्रे कथयति, तदेव न प्रातिपदिकार्थत्वं यदि तत्र अस्ति भोः, तर्हि प्रातिपदिकार्थे प्रथमा इत्येव खलु भवतु, कुतः वचनग्रहणं क्रियते इति चेत् तदेव वचनग्रहणं व्यर्थम् इत्यतः न, तर्हि वचनग्रहणं न कर्तव्यं। कुतः कथयति, इहेति मूले उक्तं खलु, इह उक्तार्थत्वात् विभक्तेः अप्राप्तौ वचनम् इति कथयति। प्रकृतिभिरेव एकत्वादिनाम् उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन प्रथमा विभक्तेः अप्राप्तौ तदर्थं वचनग्रहणम् इत्यर्थः। एवं खलु। प्रकृतिभिः एव एकत्वादिनाम् उक्तत्वात्, नाम प्रकृतिः या वर्तते, एकः इत्यत्र एक, द्वौ इत्यत्र द्वि, बहवः इत्यत्र बहु इति एवं प्रकृतयः वर्तन्ते खलु। ताभिरेव प्रकृतिभिः तत्र एकत्वादिनाम् अर्थः उपस्थितः भवति खलु। अतः तत्र न्यायः वर्तते, कः, उक्तार्थानामप्रयोगः इति। मानवः अतः कथयति इति न्यायेन, नाम यस्य अर्थः उक्तः भवति तस्य अर्थस्य प्रयोगः तस्य प्रयोगः न कर्तव्यः। इदानीम् एकत्वस्य अर्थः उक्तः खलु, नाम एक इति प्रकृत्या एव एकार्थः गतः भवति खलु। एक इति प्रकृत्या एव एकत्वार्थः अवगतः भवति खलु। तर्हि तमेव अर्थं वक्तुं पुनः तत्र विभक्तिः वक्तव्या इति नास्ति। द्विरुक्तिः सा, द्विरुक्तिः च दोषाय भवति। अतः एव अयं न्यायोऽपि आवश्यकः, उक्तार्थानाम् अप्रयोगः। नाम येषाम् अर्थः उक्तः वर्तते तेषां प्रयोगः न कर्तव्यः। एवं खलु। किञ्च एवमेव राम अथवा कृष्णश्रीः ज्ञानम् इत्यादीनि यानि उदाहरणानि दृष्टानि, तत्रापि उक्तार्थानाम् अर्थः उक्तः भवति इति न शङ्कनीयम्। अत्र कस्य अर्थस्य विषये चर्चा क्रियते? अत्र सङ्ख्यार्थस्य विषये चर्चा क्रियते। राम इति प्रातिपदिके उच्चारिते सति सङ्ख्याबोधः न भवति खलु। मानव एकद्वि बहु इति सङ्ख्यावाचकाः शब्दाः मूलतः तेषां या प्रकृतिः वर्तते तया प्रकृत्या अपि अर्थबोधः जायते एव खलु। अतः एवम् अर्थबोधे जाते सति पुनः एकत्वादि अर्थबोधकविधायकाः सुऔजस् इत्यादयः प्रत्ययः, नाम एषा प्रथमा विभक्तिः नैव कर्तव्या, द्विरुक्तिदोषः भवति। उक्तार्थानाम् प्रयोगः इति न्यायः आगत्य तिष्ठति। उक्ताः प्रकृत्या एव एकत्वाद्यर्थः उक्तः, तर्हि एकत्वाद्यर्थबोधनाय विभक्तयः विधेयाः इति न कर्तव्यं। पुनः प्रयोगः न कर्तव्यः, अनिष्टता भवति। एवं खलु। एवं किल कथयति इति न्यायेन प्रथमा विभक्तेरप्राप्तौ तदर्थं वचनग्रहणम् इत्यर्थः खलु। नाम उक्तार्थानामप्रयोगः इति न्यायद्वारा प्रथमा विभक्तिः अत्र न प्राप्यमाणा वर्तते। एतन्न्यायबलात् तस्याः बाधः जायमानः वर्तते। ऋषिभिरेव आविष्कृतः अयं न्यायः। विरुक्तिदोषात् रक्षणं भवतु एतदर्थं कथयति। तदर्थं वचनग्रहणम् इत्यर्थम् अतः वचनग्रहणं कृतं वर्तते इति भावः कथयति। तथा च विभक्तिः इह अनुवादिका शब्दसाधुत्वार्थं प्रयोज्य। एवं खलु। नाम या विभक्तिः सुप्रत्ययः यः विधीयते, एकवचने वा द्विवचने औ प्रत्ययः, बहुवचने जस् इति प्रत्ययः,
सा विभक्तिः अत्र अनुवादिका वर्तते, नाम उक्तस्य अर्थस्य अनुवादं करोति तावदेव। तमेव अर्थं पुनः कथयति। तथापि प्रयोज्य, कुतः प्रयोज्य? शब्दसाधुत्वार्थं। शब्दसाधुत्वार्थं नाम तदेव, न केवला प्रकृतिः प्रयोक्तव्या न वा प्रत्ययः इति अस्ति खलु। कथ्यते इति अनभिहितसूत्रभाष्यसिद्धन्यायात् इति भावः। अयं न्यायः ऋषिणा उक्तः वर्तते, न केवला प्रकृतिः प्रयोक्तव्या न वा प्रत्ययः। प्रकृतिप्रत्ययाभ्यां निष्पन्नं पदं प्रयोक्तव्यम्, अपदन्न प्रयुञ्जीत इत्यपि ऋषिभिरुच्यते। पदस्य प्रयोगः कर्तव्यः, अपदस्य प्रयोगः न कर्तव्यः। अपदन्न साधु, पदमेव साधु। एवं खलु। कथयति इदमेव अभिप्रेत्य उक्तं भाष्ये, उक्तेष्वपि एकत्वादिषु प्रथमा इति। नाम अर्थाः एकत्वादयः अर्थाः उक्ताः प्रकृतिभिरेव यदि, तर्हि अपि प्रथमा विभक्तिः तत्र भवति। कुतः? शब्दसाधुत्वार्थम् अथवा साधुत्वार्थं तदपेक्षितमेव इति। एवं खलु। ततः तत्र अग्रे कथयति, मात्रग्रहणात् कारकाद्याधिक्ये प्रथमा न भवति। सर्वत्र मात्रग्रहणं कृतमस्ति खलु, मानव। इदानीं यथा द्वितीया विभक्तिः वर्तते, तत्र किं मूलतः प्रातिपदिकं नास्ति इति नास्ति खलु। प्रातिपदिकार्थः, प्रातिपदिकमपि अस्ति, प्रातिपदिकार्थोऽपि वर्तते। एवं खलु। परन्तु कारकाधिक्यं भवति, कर्मकारकं भवति। एवं खलु। क्वचित् करणकारकं भवति, क्वचित् सम्प्रदानं भवति, क्वचित् अपादानं भवति, क्वचित् सम्बन्धः भवति, क्वचित् तत्र अधिकरणं भवति। अतः प्रातिपदिकार्थे सति तत्र कारकाधिक्यं यदि भवति, एवं खलु, कारकाधिक्यं यदि जातं भवति तदा प्रथमा न भवति इत्यपि मात्रग्रहणस्य प्रयोजनं भवति। तदा प्रथमा विभक्तिः न भवति, वा न वा? अन्यथा प्रातिपदिकार्थस्तु सर्वत्र वर्तते। यत्र सप्तमी यस्मात् प्रातिपदिकात् विधीयमाना वर्तते तत्रापि प्रातिपदिकार्थः वर्तते, परन्तु तत्र कारकाधिक्यं भवति। अतः कारकाधिक्ये सति तत्र प्रथमा विभक्तिः न भवतु, एतदर्थं तत्र प्रातिपदिकार्थ सर्वत्र मात्रग्रहणं कृतं। यद्यपि सूत्रे तु सकृत एव मात्र इति ग्रहणं कृतं, मात्रे इत्युक्तं, परन्तु सर्वत्र तस्य सम्बन्धः भवति। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायं पुरस्कृत्य इति भावः। एवं खलु। इति अग्रे कथयति, अत्र अर्थे प्रथमा इत्येव सूत्रयितुम् उचितम् इति प्रौढमनोरमादौ प्रपञ्चितम्। नाम लिङ्गपरिमाणवचनमात्रे प्रथमा इति एतावत् दीर्घं सूत्रं यत्कृतं तत्सूत्रापेक्षया अर्थे प्रथमा इत्येव कथयति चेदपि सर्वं सिद्धं भवति। तत् कथञ्च सिद्धं भवति इत्येतदर्थं तु प्रौढमनोरमाग्रन्थ एव द्रष्टव्यः। तत्र काः युक्तयः सप्रमाणं कृताः वर्तन्ते तत्रैव द्रष्टव्यम्। अतः प्रकृतग्रन्थानुसारम् अथवा सूत्रानुसारं तु अत्र एतावन्तः विचाराः अस्माभिः बुद्धौ स्थापनीयाः प्रथमा विषये। समीचीनम्। ततः अग्रे उच्यते,
सम्बोधने च इति सूत्रं वर्तते। सम्बोधने इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। च इति अव्ययं भवति। तत्र नाम प्रकृते प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रात् प्रथमा इत्यनुवर्तते। व्याख्याता किं कथयन्नस्ति तत् पश्यामः। इहेति सः सूत्रार्थे प्रविष्टः। अस्तु, एवं खलु। प्रथमा इत्यनुवर्तते। अधुना व्याख्यातारं पश्यामः। इहेति मूले उक्तम्। इह प्रथमा स्यात्। इह नाम सम्बोधने। व्याख्याता कथयति सम्बोधने अधिके गम्ये अपि प्रथमा स्यादित्यर्थः। अत्रापि सम्बोधनाधिक्ये इति वक्तव्यम्। सम्बोधनं यस्य क्रियमाणं वर्तते, यञ्शब्दमादाय क्रियमाणं वर्तते, तस्मिन् शब्दे अपि प्रातिपदिकार्थः भवत्येव। एवं खलु। प्रातिपदिकार्थे सति सम्बोधनाधिक्यं सम्बोधनाधिक्यार्थः अथवा सम्बोधनार्थाधिक्यमपि यदि भवति तदापि प्रथमा विभक्तिः भवतु इत्येतदर्थमिदं पृथक् सूत्रम् उक्तम्। कथयति सम्बोधनम् अभिमुखीकृत्य ज्ञापनं। सम्बोधनं नाम कञ्चन अभिमुखीकृत्य ज्ञापनं। ज्ञापनं नाम कस्यचित् विषयस्य कथनम् अथवा कथयितुम् आरम्भः वा अथवा तस्य आकारणम् अथवा तदेव अभिमुखीकृत्य ज्ञापनं। हे राम इति कथयति उदाहरणत्वेन। मां पाहीति शेषः। हे राम मां पाहि, मम रक्षणं कुरु इति अर्थः। कथयति इह रामं प्रति मद्रक्षणं ज्ञाप्यं भवति। रामं प्रति मद्रक्षणं नाम मम रक्षणं ज्ञाप्यं भवति। एवमेव यद्यदुद्देश्यमादाय वयं ज्ञापयामः कञ्चन जनं तत् उद्देश्य परकं कार्यं ज्ञाप्यं भवति। यथा हे सखे अत्र आगच्छतु अथवा हे मित्र अत्र आगच्छतु। तर्हि तत्र मित्रं प्रति अत्र आगमनं ज्ञाप्यं भवति इति शास्त्रीयया भाषया यदि वक्तव्यं तर्हि। अन्यथा सम्बोधनं व्यावहारिकम् अस्माभिः व्यवह्रियते, वयं जानीमश्च किं भवति सम्बोधनम् इति। अत्र इदानीं मूले अनुक्ताः अपि केचन विचाराः सन्ति उच्यमानाः। ते विचाराः अस्माभिः पठनीयाः। एवं खलु। अतः नाम सम्बोधनविषये एव किञ्चित् तत्र वैयाकरणमञ्जूषाग्रन्थस्य विचाराः द्वित्राः अत्र उपस्थाप्यमानाः वर्तन्ते। ईषत् प्रौढत्वं भजन्ते, तथापि यथामति शृणुमः। मञ्जूषां पश्यन्ति चेत् तत्र इतोपि विस्तरेण स्पष्टीभविष्यति। शृणुमः। अस्तु, कथयति न च हे राजन् सार्वभौमो भव इति किञ्चन वाक्यं वर्तते। एवं खलु। तत्र हे राजन् इत्यत्र इति पदं सम्बोधने वर्तते। तस्य रूपसिद्धिः अस्माभिः तत्र शब्दाधिकारप्रकरणे हलन्तपुल्लिङ्गपठनवेलायां कृता विस्तरेण। सुप्रत्ययः तत्र नैव श्रूयते। नङि सम्बुद्ध्यो इत्यनेन नकारस्य लोपोऽपि न भवति, न लोपः प्रातिपदिकान्तस्य इति सर्वं पूर्वं पठितम्। अत्र सम्बोधनचर्चा, सम्बोधनार्थचर्चा काचित् कृता, काचिच्च उद्ग्रन्थस्थविचारमादाय क्रियमाणा वर्तते। कथयति हे राजन् सार्वभौमो भव। कथयति इत्यत्र सार्वभौमशब्दादपि सम्बोधनप्रथमा स्यादिति वाच्यम्। हे राजन् त्वं सार्वभौमः भव। तर्हि सार्वभौम इति राजन् इत्यस्य शब्दस्य विशेषणत्वेन भासते खलु, अथवा अस्ति इति उच्यते यदि, तर्हि अत्रापि सार्वभौमशब्दादपि तत्र
सार्वभौमशब्दस्यापि सम्बोधनत्वं स्यात् खलु। सम्बोधनत्वं यदि स्यात् तर्हि एकवचनं सम्बुद्धौ इति सुप्रत्ययस्य सम्बुद्धिसंज्ञायाम् एङ्हरस्वात् सम्बुद्धेः इत्यनेन सूत्रेण सोर्लोपः खलु स्यात्, यथा हे राम इत्यत्र विहितः तथा। परन्तु कथमस्मिन् वाक्ये तर्हि राजन् इति शब्दस्य सार्वभौम इति शब्दस्य सम्बोधनत्वं न, यतोहि सम्बोधनत्वं नास्ति, अतः कृत्वा एव सोर्लोपः तत्र न खलु जायमानः वर्तते, सुप्रत्ययः तत्र अस्ति खलु। एवं खलु कथयति इत्यत्र सार्वभौमशब्दादपि सम्बोधनप्रथमा स्यादिति वाच्यं, न च वाच्यं, न च इत्यत्र अन्वयः वर्तते, न च एवं वक्तव्यं। कथयति सम्यक् बोधनं हि सम्बोधनम् इति। पूर्वं किमुक्तं? सम्बोधनम् अभिमुखीकृत्य ज्ञापनम् इति लक्षणमुक्तं खलु। इतोपि तत्र स्पष्टतया उच्यमानं वर्तते सम्यक् बोधनं हि सम्बोधनं। कथयति समित्युपसर्गबलात्, नाम सम् इति उपसर्गबलात् एतादृशः अर्थः अत्र अस्माभिः ज्ञेयः। कथयति अग्रे श्रोत्री विशिष्य राजत्वादिना ज्ञाते सति, इदं लक्षणं बुद्धौ स्थापनीयं। किं? सम्यक् बोधनं हि सम्बोधनं। श्रोतरि विशिष्य राजत्वादिना ज्ञाते सति तं प्रति कश्चिदर्थः ज्ञापयितुं शक्यः, नान्यथा। श्रोतरि नाम श्रोता यः वर्तते तस्मिन् विशिष्य राजत्वादिना ज्ञाते सति, राजत्वादिना सः जानाति, बोधं प्राप्नोति, ज्ञाते सत्येव तं प्रति कश्चिदर्थः ज्ञापयितुं शक्यते, नाम कश्चिदर्थः बोधयितुं शक्यः, अन्यथा न। कथयति ततश्च सम्बोधनविभक्तिः इयम् अनुवाद्यविषया एव इति लभ्यते। एवं खलु, अनुवाद्यविषया एव अस्ति एषा सम्बोधनविभक्तिः, न तु विधेयविषया। नाम विधेयविषया नास्ति। नाम प्रथमान्ततया यः जनः तत्र भवति प्रसङ्गानुरोधेन, यथा अत्र राजा वर्तते, तस्य प्रथमान्तस्य उच्यमानस्य एव अनुवादविशेषं सम्बोधनविभक्तिं करोति इति। विशेषेण विधेयविषया नास्ति। कथयति तथा च सार्वभौमत्वस्य विधेयस्य, सार्वभौमत्वस्य तु अत्र विधेयत्वं वर्तते। एवं खलु। इदानीम् असिद्धत्वेन तच्च अधुना न सिद्धं वर्तते, तत्तु भविष्यति। कथयति अनुवाद्यत्वाभावात्, नाम अधुना तु राजा एव केवलः सिद्धः वर्तते, सः सार्वभौमः अस्ति इति विषयः सिद्धः न जातः वर्तते, अतः अनुवाद्यत्वं न भवति। कथयति सार्वभौमशब्दात् सम्बोधनविभक्तिरिति न सार्वभौमशब्दात् सम्बोधनविभक्तिरिति मञ्जूषायां विस्तरः इति प्रथमा विभक्तिः। नाम मञ्जूषाग्रन्थे एवं प्रसिद्धिः उक्ता वर्तते। नाम यः विषयः सिद्धः वर्तते, पुरतः वर्तते, एवं खलु, यस्य अभिमुखीकृत्य ज्ञापनम् अस्माभिः क्रियमाणं वर्तते, यः पुरतः सामान्यतया उपस्थितः, विशेषतया पुरतः उपस्थितः वर्तते, तत्रैव सम्बोधनं युज्यते। यत् पुरतः उपस्थितमेव नास्ति, यत् सिद्धमेव नास्ति, यद् भविष्यति, भाविनि काले अस्ति यत्, तस्य सम्बोधनं न युज्यते। अतः राजा अस्ति अधुना, तस्य सार्वभौमत्वं न सम्पन्नं वर्तते, सार्वभौमत्वं तस्य अग्रे भविष्यति। अतः सार्वभौमत्वस्य अधुना अनुत्पत्तौ तत्र सम्बोधनविभक्तेः अनुवाद्यत्वमपि न भवति। आम्, राजा पुरतः वर्तते, विद्यमानः वर्तते, तस्य अनुवाद्यत्वं भवति, तमेव राजानं सम्बोधनप्रथमा अपि बोधयति। यतोहि सिद्धः अस्ति सः, तत्रैव सम्बोधनम् इष्टं, यत्तु सिद्धं नास्ति तत्र सम्बोधनं नेष्टमिति आर्थिकः विचारः कश्चन। यद्यपि अस्मिन् विषये तथा सूत्रादिकं किमपि नास्ति, परन्तु आर्थिकविचारैः एतादृशाः सिद्धान्ताः सिद्ध्यन्ति इति, अथवा आविष्क्रियन्ते एतादृशाः सिद्धान्ताः इति प्रौढग्रन्थे मञ्जूषाग्रन्थे प्रतिपादितं वर्तते। अतः सः ग्रन्थः इतोपि जिज्ञासा यदि विस्तरेण स्यात् तर्हि तत्र द्रष्टव्यः। परन्तु तत्रत्यः सारः अत्र व्याख्यात्रा प्रस्तुतः। अयमपि विषयः यदि ध्यानेन श्रुतः तर्हि अत्रत्यः भावः कः इति सिद्धान्ततया वयं
परिगणयितुम् अथवा गृहीतुं शक्नुमः नितान्तम्। एवं खलु। ततः अग्रे किमुक्तम् इति प्रथमाविभक्तिः, नाम प्रथमाविभक्तिः सम्पन्ना। समीचीनं। तर्हि एतावता अस्माभिः किं पठितं? प्रथमाविभक्तिः प्रातिपदिकार्थलिङ्गपरिमाणवचने अपि च तत्र सम्बोधने च भवति इति। इदानीम् अग्रे कारके इति सूत्रम् आरप्स्यते। परन्तु पश्यन्तु, शास्त्रे अत्र जिज्ञासां कुर्वन्ति बहवः, किं प्रथमाविभक्तिः कारकविभक्तिः नास्ति वा, अथवा प्रथमाविभक्तेः कारकविभक्तित्वं न भवति वा इति चेत् शास्त्रविधानदृष्ट्या एषा विभक्तिः कारकेन विहिता वर्तते। यथा कर्मणि द्वितीया, कर्मकारके द्वितीया विभक्तिः विहिता वर्तते। एवं खलु। एवमेव करणे तृतीया विहिता वर्तते, सम्प्रदाने चतुर्थी विहिता वर्तते, अपादाने पञ्चमी, अधिकरणे सप्तमी। यथा अन्येषु कारकेषु विशेषेण नामग्राहं विभक्तिविधानं कृतं वर्तते, नाम विभक्तिनामग्राहं विधानं कृतं वर्तते, तद्वत् प्रथमाविभक्तेः कारके विशेषेण विधानं तत्र न कृतं वर्तते। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्युच्यते। एवं खलु। आम्, प्रातिपदिकार्थः यः अस्माभिः दृश्यमानः भवति सः कदाचित् क्वचित् कर्ता अपि भवति। एवं खलु। परन्तु कर्तरि प्रथमा विभक्तिः इति नोच्यते इति अवधानं कर्तव्यम् अत्र। कर्तरि प्रथमा विभक्तिः इति नोच्यते। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्येव उच्यते। एवं खलु। अनुक्ते कर्तरि च तृतीया विभक्तिः अपि भवति, तद् अग्रे पठिष्यते अस्माभिः। कर्तृकरणयोस्तृतीया। परन्तु कर्तरि प्रथमा विभक्तिः भवति इति नोच्यते। अतः प्रथमा विभक्तिः तत्र साक्षात् कारकेन विहिता वर्तते। अतः कारकविभक्तिः एषा वस्तुतः न इति उच्यते। आम्, प्रातिपदिकार्थः कदाचित् संयोगवशात् क्वचित् कारकम् अपि अस्ति, कर्तृकारकम् अपि वर्तते। तस्मिन् स्थले एषा विभक्तिः तत्र कारकत्वं गृहीतुं शक्नोति, अथवा कारके अस्ति इति वक्तुं शक्यते। वस्तुतः कारकविभक्तिः एषा सूत्रमाध्यमेन तु नास्ति इति भावः। समीचीनं भवतु। इदानीं वयम् अग्रे गच्छामः। तत्र सूत्रं व्याख्याता कथयति, अथ द्वितीया विभक्तिः। यतोहि प्रथमादिविभक्तिक्रमेण अत्र कारकाणि व्याख्यास्यन्ते अथवा विभक्त्यर्थाः वक्ष्यन्ते इति पूर्वमेव उक्तम्। अतः क्रमशः अग्रे बोधयिष्यति ग्रन्थकारः। द्वितीया विभक्तिप्रकरणं महत्प्रकरणं वर्तते। नाम यथा प्रथमा विभक्तिः केवलेन सूत्रद्वयेन अस्माभिः उपसंहृतं, तद्वत् तु अत्र न इति। अस्तु। आम्, तत्र कथयति सूत्रं कारके, मूले अस्ति खलु, कारक इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति, कारके इति। इत्यधिकृत्य नाम अधिकारसूत्रम् इदं भवति। इतः आरभ्य, नाम इदं तु पश्यन्तु, प्रथमाध्यायस्य चतुर्थपादस्य 23तमं सूत्रं वर्तते। तत्र अयम् अधिकारः अष्टाध्यायीक्रमे तत्र तत्प्रयोजको हेतुश्च इत्यतः प्राक् कारके इत्यस्य अधिकारो भवति। अर्थात् प्रथमाध्यायस्य चतुर्थपादस्य पञ्चपञ्चाशं सूत्रं भवति। तत्प्रयोजको हेतुश्च, ततः पूर्वं कारके इत्यस्य
क्षेत्रम् अस्माभिः ज्ञेयं। तत्रत्या च अष्टाध्यायी अस्माकं पुरतः स्यात्। समीचीनम्। अस्तु, कथयति संज्ञा वक्ष्यन्ते, नाम संज्ञाः, शाकल्यलोपः अस्ति तत्र, अतः विसर्गः न श्रूयते। संज्ञाः वक्ष्यन्ते इति शेषः, नाम अस्माभिः अग्रे संज्ञाः वक्ष्यन्ते इति भावः। एवं खलु? नाम कारकाणामपि भिन्नाः भिन्नाः संज्ञाः सन्ति, अथवा कारकस्य भिन्नाः भिन्नाः कारकस्य भिन्नानि भिन्नानि नामानि संज्ञाः वर्तन्ते, ताः अग्रे वक्ष्यन्ते। समीचीनम्। अपादानादीनि अष्टाध्यायीक्रमेण वक्ष्यन्ते। अत्र तु विभक्तिक्रमानुरोधेन कर्मादीनि वक्ष्यन्ते। एवं किल? ततः तत्र कथयति व्याख्याता, क्रियाजनकं कारकं करोति क्रियां निर्वर्तयति इति भाष्ये व्युत्पत्तिदर्शनात् तदिदं कारकलक्षणम् अस्माभिः पाठारम्भे अपि चर्चितमासीत्, भवन्तः स्मरेयुः। अग्रे कथयति, ब्राह्मणस्य पुत्रं पश्यति इत्यत्र ब्राह्मणस्य अन्यथा असिद्धत्वान्न कारकत्वम्, अन्यथा सिद्धत्वान् न कारकम्, असिद्धत्वात् न सिद्धत्वात् इत्येव, नाम प्रकृते तदेव इदम् अपि पूर्वम् उक्तमासीत्। नाम ब्राह्मणस्य इत्यत्र षष्ठी वर्तते, सा षष्ठी सम्बन्धे वर्तते। अस्याः षष्ठ्याः अत्र यः ब्राह्मणः वर्तते सः ब्राह्मणः दर्शनक्रियायाः जनकः नास्ति, न च दर्शनक्रियां निर्वर्तयति, करोति वा। कश्चन अन्यः ब्राह्मणस्य पुत्रं पश्यन्नस्ति, क्षत्रियः ब्राह्मणस्य पुत्रं पश्यति इति वा तत्र नाम क्षत्रियः इति कर्ता कश्चन अध्याहृत्य प्रयोक्तुं शक्यः, वक्तुं शक्यः। एवं खलु? अतः नाम तदेव सम्बन्धे अत्र षष्ठीविभक्तिः भवति। सम्बन्धस्य साक्षात् क्रियाजनकत्वम् अथवा क्रियानिर्वर्तकत्वं न भवति इति कृत्वा तस्य कारकत्वमपि न भवति। अतः एव उक्तं ब्राह्मणस्य अन्यथा सिद्धत्वात् न कारकत्वं, नाम तस्य क्रियायां क्रियाजनकत्वं न भवति इति कृत्वा कारकत्वमपि तस्य न भवति इति, अथवा क्रियानिष्पत्तौ सहकारित्वं वा न भवति इति। एवं खलु? यतोहि ब्राह्मणः नास्ति चेदपि तद्विना अपि पुत्रस्य दर्शनं शक्यते खलु। क्षत्रियः पुत्रं पश्यति, ब्राह्मणस्य पुत्रं पश्यति इति चेत् तत्र सम्बन्धः अस्ति ब्राह्मणेन सह, अतः तत्र षष्ठी विभक्तिः भवति। क्रियायाः जनने अथवा क्रियायाः निष्पत्तौ निर्वृत्तौ वा ब्राह्मणस्य अत्र यत्किमपि कार्यमेव नास्ति, अतः अस्य कारकत्वमपि न भवति इति भावः। एवं खलु? अग्रे कथयति, अग्रे सूत्रम् इदानीम् आरभ्यते। तत्र कर्मणि द्वितीया विभक्तिः भवति इति अग्रे वक्ष्यते, यतोहि द्वितीयां विभक्तिं वयं पठन्तः स्मः। परन्तु तत्र किं नाम कर्म इति अस्माभिः अत्र ज्ञेयं वर्तते। तत्र इदम् एकं सूत्रम् अग्रेपि सूत्रं पठिष्यते, नाम कर्मविधायकानि अन्यानि अपि अग्रे सूत्राणि अस्माभिः पठिष्यन्ते। सद्यः इदं प्रथमं सूत्रम् अत्र कर्मविधायकम् अस्माभिः पठ्यमानं वर्तते। तत्र कर्तुरीप्सिततमं कर्म इति अस्ति अग्रिमं सूत्रम्। तर्हि कारकप्रकरणस्यापि अत्र सूत्राणि वक्ष्यन्ते, किञ्च विभक्तिप्रकरणस्यापि सूत्राणि अत्र प्रसङ्गानुरोधेन प्रक्रियानुरोधेन अग्रे प्रकरणे वक्ष्यन्ते। कथयति, तत्र आदौ पदच्छेदः अस्माभिः ज्ञातव्यः खलु, ततः व्याख्यायां प्रविशामः। तत्र कर्तुः इति प्रथमं पदं भवति, षष्ठ्यन्तं तत्पदं, षष्ठीविभक्तेः एकवचनान्तं भवति। ईप्सिततमं
इति अपि प्रथमान्तमेव पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। कर्म इति प्रथमान्तं भवति, इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति। आहत्य त्रीणि पदानि अस्मिन् सूत्रे सन्ति। तत्र कारकेति अधिकारं तु अधिकारस्तु अत्र भवत्येव, अनुवर्तते, सम्बध्यते एव। तत्र अतिशयेन ईप्सितम् ईप्सिततमम् एवं खलु, तदग्रे वक्ष्यति। व्याख्याता कथयति कारके इत्यनुवृत्तं प्रथमया विपरिणम्यते। तत्र सप्तम्यन्ततया वर्तते खलु, अत्र प्रथमतया विभक्तिविपरिणामं स्वीकृत्य आगच्छति इति भावः। कथयति आप्तुम् इष्यमाणम् ईप्सितम् एवं खलु। आप्लु व्याप्तौ अस्मात् नाम इति धातोः, आप्लु इति लिदित् धातुः वर्तते, लिदित् इति धातोः आप् इति अवशिष्यते। कथयति अस्मात् सन्नन्तात् मतिबुद्धिपूजार्थेभ्यश्चेति वर्तमाने क्तः नाम ईप्सितशब्दस्य रूपसिद्धिं कथयति। तत्र आज्ञप्रधामीत् इत्यादीनि सूत्राणि अग्रे ईदादेशविधायकानि सूत्राणि तिङन्तप्रपञ्चनसमये पठिष्यन्ते। तत्र इतोपि विस्तरेण ईप्सितशब्दस्य रूपसिद्धिः अस्माभिः ज्ञाता भविष्यति। सद्यः सामान्यतया परिचाययन्नस्ति ईप्सितपदं, नाम अत्र का प्रकृतिः, कश्च प्रत्ययः वर्तते। नाम आप्लुव्याप्तौ इति अत्र धातुः भवति, सन्नन्तः च ईप्सित इति प्रयोगः भवति। ईप्स इति सन्नन्तधातोः अपि क्तप्रत्ययः अत्र विहितः भवति। स च क्तप्रत्ययः मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन वर्तमाने विहितः भवति इति। एवं खलु। तत्र किमुक्तं मतिबुद्धिपूजार्थेभ्यः इति वर्तमानार्थे क्तप्रत्ययः इति उच्यते। तत्र च मतिः इच्छा नाम मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रे मतिः इच्छा, मतिशब्दस्य इच्छार्थः वर्तते। कुतः? बुद्धेः पृथग्ग्रहणात्। यदि मति अपि च बुद्धिः अत्र समान एव अर्थः स्वीकृतः तर्हि तु द्विरुक्तिदोषः स्यात्, अन्यतरस्य च पाठः व्यर्थः स्यात् इति चेत् तथा न। मतिशब्दः अत्र इच्छार्थे प्रयुक्तः वर्तते इति अस्ति अत्र मुख्यः विषयः। एवं खलु। अग्रे कथयति तस्य च वर्तमाने इति कर्तरि षष्ठी इति। नाम तत्र षष्ठी, तत्र इदं सूत्रमपि अस्माभिः अग्रे पठिष्यते। तेन उच्यते वर्तमानार्थस्य तस्य योगे षष्ठी स्यात् इति। एवं खलु। अतः प्रकृते तत्र उदाहरीते राज्ञां मतः बुद्धः पूजितः वा, अतः कर्तुः इत्यत्र षष्ठी खलु उच्यमाना वर्तते। सा षष्ठी कथं सिद्ध्यति इति अत्र विमर्शः क्रियमाणः वर्तते। तदिदं सूत्रं च अग्रे विस्तरेण अस्माभिः पठिष्यते एव। इदानीम् ईप्सित शब्दात् तमप प्रत्ययः भवति, अतिशायार्थे सः भवति। अतः तादृशतमबन्तात् अत्र कः अर्थः लब्धः भवति इति कथयति अग्रे। किम्? अतिशयेन ईप्सितम् ईप्सिततमम् इति। समीचीनम् इति अग्रे उक्तं। नाम ईप्सिततमम् इत्यस्य अर्थः अतिशयेन ईप्सितम्। कथयति अग्रे धातुव्यापाराश्रयः कर्ता। एवं खलु। नैव, धातुपात्तव्यापाराश्रयः कर्ता। तत्र धातोः अर्थद्वयं भवति खलु, फलं व्यापारश्च। अतः धातुना उपादीयते यः व्यापारः, नाम धात्वर्थः भवति यः व्यापारः, तदाश्रयः व्यापाराश्रयः भवति कर्ता। व्यापारस्य आश्रयः भवति कर्ता। कथयति किमर्थमिदं वदन् अस्ति इति अग्रिमां पङ्क्तिम् अग्रिमं विवरणं पठित्वा ज्ञातं भविष्यति। कथयति केन आप्तुम् इति आकाङ्क्षायां कर्तृविशेषणीभूतव्यापारेण इत्यर्थात् लभ्यते। कर्तुः ईप्सिततमं कर्म। एवं खलु। नाम तत्र सूत्रार्थः क्रियते कर्तुः क्रियया इति। क्रिया नाम व्यापारः अथवा व्यापारः नाम क्रिया इति।
तर्हि सः अर्थः कुतः लभ्यते? सः अर्थः युक्त्या अत्र लभ्यते इति युक्त्यैव सा युक्तिः एव अत्र उच्यमाना वर्तते। तर्हि केन आप्तुम्, आप्तुं नाम सम्बन्धुम् अथवा प्राप्तुं, केन आप्तुम् इति आकाङ्क्षायां कर्तृविशेषणीभूतव्यापारे व्यापारेण नाम कर्तृविशेषणीभूतः यः व्यापारः वर्तते, नाम कर्तरि अन्वयः वर्तते यस्य व्यापारस्य, यस्य अन्वयः नाम सम्बन्धः वर्तते यस्य व्यापारस्य नाम यस्याः क्रियायाः, तया क्रियया, अतः कर्तुः क्रियया इति अर्थः लभ्यते। नाम एषः अर्थः, अयम् अवगमः अत्र जायते इति भावः। तत्फलितमाह नाम एवं रीत्या अत्र विशिष्टार्थं पुरस्कृत्य सूत्रार्थः फलितः भवति। कर्तुः क्रियेत्यादिन मूले उक्तं खलु, कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति। कर्तुः क्रियया आप्तुम्, आप्तुम् अर्थात् सम्बन्धुम्, एवं खलु। यद् इष्टतमं भवति क्रियया आप्तुम् अर्थात् क्रियया अत्यन्तम् अभीष्टं यद्भवति अथवा इष्टं यद्भवति तत्कारकं कर्मसंज्ञं भवति इति अस्य स्पष्टीकरणम् उदाहरणमुखेन विस्तरेण भविष्यति। एवं खलु कथयति, क्तप्रत्ययोपात्तं वर्तमानत्वं तु न विवक्षितम्। एवं खलु, नाम तत्र ईप्सिततमम्, ईप्सित इत्यत्र वर्तमाने क्तप्रत्ययः कृतः वर्तते खलु, अतः तत्र मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन वर्तमाने क्तप्रत्ययः कृतः खलु, अतः तेन उपात्तं नाम तेन गृहीतम् अथवा प्रापितं वर्तमानत्वं तु अत्र न विवक्षितं। कथयति, तेन कटं करोति कृतवान् इत्यादौ न अव्याप्तिः। कटं करोति कटं कृतवान् इत्यादिषु तत्र अव्याप्तिः न भवति, नाम तत्रापि कटस्य कर्मत्वं भवत्येव इति। कटं करोति इत्यत्रापि तस्य कर्मत्वम् अस्ति एव, कटं कृतवान् इत्यत्रापि तत्र कटस्य कर्मत्वं भवत्येव, अतः कर्मत्वात् तत्र द्वितीया विभक्तिः भवत्येव इति भावः। अतः कर्म यद्वर्तते तस्य वर्तमानस्थितिरेव अपेक्षिता वर्तते, वर्तमाने एव तस्य अस्तित्वम् उपस्थितिः वा अपेक्षिता वर्तते, अथवा कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं भवेत् इति कर्तुः वर्तमानक्रियया इति तु अर्थः नास्ति। तथा यदि स्यात् तर्हि वर्तमाने एव यः वर्तते तस्यैव कर्मत्वं स्यात्। यः तु सम्पन्नः कटं कृतवान् इत्यादिषु तत्र यत्तु कटः यः तु कर्मरूपः सम्पन्नः तस्य कर्मत्वं न स्यात्। तथा चेत् भूते यदि कर्म वक्तव्यं तर्हि तस्य तत् कर्मत्वमेव न स्यात्। कर्मत्वं यदि न स्यात् तर्हि कटं कृतवान् इत्यादिषु तत्र द्वितीया न स्यात्। कुतः? तस्य कर्मत्वाभावात् वा न वा इति कश्चन विशेषः उक्तः। ततः कथयति, आप्तिः सम्बन्धः। आप्तिर्नाम नाम तत्र ईप्सिततमं कर्म इत्यत्र उक्तं खलु, तत्र आप्लु धातुः भवति मूलतः खलु। तत्र आप्तुम् अर्थात् सम्बन्धुम् इति अर्थः लभ्यते। तर्हि तत्र आप्तिः नाम तस्य मूले यः भावः वर्तते, या क्रिया वर्तते, तस्य अर्थं सम्यक्तया बोधयति। नाम आप्लु धातुना अत्र किं ग्राह्यम्? ईप्सिततमम् इत्यत्र आप्लु धातुः वर्तते खलु, तेन धातुना अत्र कः अर्थः वस्तुतः ग्राह्यः? कथयति, आप्तिः सम्बन्धः। एवं खलु, एतादृशमर्थं पुरस्कृत्य कः तर्हि अर्थः आहत्य अत्र सम्पन्नः भवति इत्येतस्मिन् विषये अपि अग्रे कथयिष्यति। तं विषयं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयन्नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।